भगवान् तथैव सापञ्चकारणं यत्र विहरितं कर्म येन मध्ये वक्षस्तमः शिशुभगवान् उग्रचन्द्ररूपकासूर्यसुधनतात्मदौ कैलासोपमनेरमिमन्दकिनमरुद्वडौ कारणिमदिरां गीतमराघुर्णितलोचनौ निधनिरनुगायर्गिश्चेरतुष्टचितेमणि अम्बभवितलं गायम् अम्बोधवनराशिनि श्रीकृतुरीवती प्रजादीव करेणवी यतस्याकते श्री भगवन्तगौरव अवचनानरो देवो शिवामसमुपस्थित अमृतां देव्यो विवस्त्रशावसङ्गिता आसां दीपादियो शीघ्रं दीपसो नैभुगयगौ बाहुदरेश्वामदिरामत्तौ श्रीवनाथौ शिरापदौ तयोरनकः ताय साकं कास्मन्निदं तगौ नारदवगास नयनदुसुतुज्योष्यान् बुद्धिभ्रं सर्वगुणः श्रीमदातादिदात्यादिरि यद्रष्टीद्यूतमासदा अन्नदेवसवो यथा निर्देरजितामपि अन्यमानिदिवं देहम् अदनान्दगुणधरम् एवं सङ्गीतमप्यन्ते कृमुगीभसुसङ्गीतम् भूतभृतकृते स्वार्थं किं केन निरवेयतः देहत्यमं नाप्रवृतं निशक्रुनागरेवद आपो विदिर्वपरिणामः प्रकृते सुमपि वा एवं साधारणं देवम् आम्बेडकरोगाप्य को विद्वानात्मसोदेव शान्तितं कुरुते सदा असदाश्रीमदां प्रसदायिनवरमदनम् आत्मभवेन भूतानि दरिद्रपरमितरे यथा कनकविद्वाङ्गो चन्द्रनिर्दिताम्यदं दिवसानं ततो लिङ्गेन नवदाविदकङ्करः हरिद्रनिरहं कम्बमुक्तमुत्रपमलेय दृष्टं यदृच्छयात्मोऽपि तद्धीतस्य परं तपः नित्यं सुषामदेकस दरिद्रश्चान्कङ्कणः इन्द्रियाणि शुष्यन्ति हिंसापि निवर्तते दरिद्रशैव युद्धन्ति साधवः समदर्शिनः सद्भिः शृणुतितं तदानरद्विशुदति साधुनां समपीडनं भगवतरणेशिणम् उपक्षे किं दानस्तं नैरशब्दिरशदाश्रयैः तदहमप्योरमादिव्यापारणश्रीमदनयोः अवमरमणिष्यामि त्रैणयोरधिरात्मनोः यदि भवतकालचक्रभूतं समस्कृतौ अभिलाषसमात्मानं बीजानीतचतुर्मलौ अतभवतावरतां स्यातं नैव यथा पुनः स्मृतिशान्मत्प्रसादेन तदादिमधुरकारो असुदैवशतान्वितं भवतापि दशरथते प्रत्यसर्वोपसम्भूयो नरभक्ति भविष्यतः श्रीशगोवाद एवमुदासते श्रीभक्तनारायणसमो नरगुरुगुणमणि प्रिया वासुदर्यमलाविदौ यस्य भागवतमो वेदशतकृतं मधुहरि दयामसानिके तथा यथास्कन्ध्यमलाविदुनौ देवर्षिरिमे प्रियतमो यदिमौ धनदात्मदं तत्तदात्मसानयिष्यामि यद्गीतं तन्महात्मनं वितं दरेणार्जुनयोः यज्ञसूर्यमेययौ आत्मनिर्देशमात्रेण विरेकतमलोकलम् कालेन निष्कासयतान्नगलो बलं तद दामोदरेण दरसदकलितां विवन्दौ निष्पेततो परमविक्रमितातिदेकस्कन्दप्रबालविटकौ कृततन्नशब्दौ ततश्रियाकरमया खगुभास्फुरन्तौ सज्जागुपेतकुजयो इव दानवेदाः ऋणं प्रणम्य शिरसा किल लोकनाथं कप्पञ्जलीतिरदशापिरमुं ततुष्मा किरणकिरणमायुधकमन्दपुरुषवरः यज्ञादत्यमिदं विश्वं रूपं ते ब्राह्मणविदं त्वमेकसर्वभूतानां देहसात्मनियेशनः त्वमेकस्थानं भगवान् विष्णुरविरहीशः समानप्रकृतिः सूक्ष्मरजः सतमो तमोमयी त्वमेव पुरुषोऽध्यक्षः सर्वशब्दविकारविद बीजमाणेष्वमग्राह्यो विकारेत्तावितरिगुणैः गुणनिव्यानभिविज्ञातं ताक्षितं गुणसङ्ग्रहः दशगुणो भगवते वासुदेवाय विदधे आत्मद्योतगुणिस्सन्नमहिमे ब्रह्मणे नमः यशावताराज्ञायन्ते शरीरेष्वशरीरिणः दैस्तेन कल्याति शरीरे वीर्येहि प्रसङ्गतेः भगवान् सर्वलोकेश भवानपि भवानेशम् अवश्रोगं स्वभागेन सम्प्रकम्पविनाशिषं नमः परमकल्याण नमः परममङ्गलम् असदेवाय शान्ताय यदुनम्बरे नमः अनदानाय नवगुणं तवानुतरकिङ्करं रसनं भव भगवतं ऋषिरासीदनुग्रातं वाणीगुणानुगतरे श्रवणोगतायाम् अष्टौकर्मसमानस्तौ पादयर्नः श्रद्धां शिरस्तवनिवासदगतप्रणामे दृष्टिशतं दर्शनेस्तु भवत्तनूनां शिशुभवाद इत्थं संस्कृतदातं भगवान् भगवतिजनः रामनतरुकलयुक्तः सहसनायकयतु श्रीभगवानुवाद यातं मम पुरे वैद्युतदिशिन करुणावनं यस्तिमतं देवराभिः विक्रं सोऽनुग्रहावृतः साधनसमधितानं सुतरमकृतपनं रसनानु भवेद्बन्धः त्वं सूक्ष्मोः सवितुर्यथा अवगततमपरमो न कुमरनन्दनं सुन्दरतो मयुधावोगा ईप्सितपरमो भवः शेषगौवाद एकगोपरिक्रमः प्रणम्य च पुनः पुनः भक्तोरु फलमामन्त्र्य जग्मतुर्दिशमुत्तरां जयजति शरणागति महाप्राणि प्रारम्भसंहितां दशमस्कन्धे पूर्वार्धे नारदशाम्भो नाम दशमोऽध्यायः श्रीहरये नमः। श्रीकृष्ण गोविन्द हरे मुरारे नाथ नारायण वासुदेव अनन्त
वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधव की भक्तवत्सल भगवान को जय। अथ एकादशोऽध्यायः श्रीशुक उवाच